इमा विश्वा भुवनानि जुक्पदृषुर्होताविषसादा पितानः स आशिषा द्रविणमिच्छमानः परमक्षदो वर आविवेश विश्वकर्मा मनसा यद्विहाया धाता विधाता परमोदसन्दृक् येषामिष्टानि समिषा वदन्ति यत्र सप्तऋषीन् पररेकमाहुः यो नः पिता जनिता यो विधाता यो नः सतो अभ्यासज्जजान यो देवानाम् नामधा एक एव तगुंसम् प्रश्नम् भुवनायन्त्यन्या तायदम् तद्रविणगुंसमस्मार्षयः पूर्वे दरितारो न भूना असोर्तासोर्तारजसो विमाने ये भूतानि समकृण्वन्निमानि ततम् विदाचयिदम् जजानान्यद्युष्माकमन्तरम् भवाति निहारेण प्रावृता जल्प्याजा सुदुर्मौस्थसादुश्चरन्ति परो दिवा परयेन पृथिव्या परो देवेभिरसुरेर्गुहायत् कटिस्विर्गर्भम् प्रथमम् दध्रापो यत्र देवाः समगच्छन्त विश्वे तमिर्गर्भम् प्रथमम् दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभावध्येकमर्पितम् यस्मिन्निदम् विश्वम् भुवनमधिश्रितम् विश्वकर्माख्यजनिष्ठदेवादिगन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनामपान् गर्भम् यदधात् पुरुत्रा चक्षुषः पिता मनसाधिधीरो घृतमेने अजनन्नन्नमाने यदेदन्ता अदृमुहन्त पूर्व आदिद्या वा पृथिवी अप्रथेताम् विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् सम्बाहुभ्याम् नवति सम्पदत्रैर्व्या वा पृथिवी जनयम् देव एकः यज्ञस्मिदासेदधिष्ठानमारम्भणम् कथमश्चिष्टिमासीत् यदि भूमिम् जनयन् विश्वकर्मा विद्यामोन्महिना विश्वचक्षाः यज्ञस्यद्वनङ्कमुसवृक्षासीद्यतोऽद्या वा पृथिवीनिष्टचक्षुः महेशिनो मनसा पृच्छते ऋतद्यदध्यतिष्ठद्भुवनानि धारयन् याते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुतेमा शिक्षा सखिभ्यो हविषस्वधावस्वयम् युजस्पदनुरञ्जुषाणः वाचस्पतिम् विश्वकर्माणमूतये मनो युजम् वाजे अद्याहुवेम स नो नेतिष्ठा हवनानि जोषते विश्वशम्भोरवसे साधुकर्मा विश्वकर्मणः मिषा वावधानस्वयैरस्वतनुरञ्जुषाणः मुख्यम् पुण्ये अभितः सपत्ना इहास्माकम् मघवा सूरिरस्तु विश्वकर्मणः हविषावर्धनेन त्रातारमिन्द्रमकृणोरवभ्यम् तस्मै विषः समनमन्दपूर्वेरयमुग्रो विहव्यो यथासत् समुद्राय वयुनाय सिन्धूनाम् पतये नमः नदीनागुम् सर्वासाम् पित्रेजुहुता विश्वकर्मणे विश्वाहामत्यगुम् हविः उदेनमुत्तरान्नयाग्ने धृतेनाहुता रायस्पोषेण सगुंसुज प्रजया च धनेन च इन्द्रेमम् प्रतरान् कृषितजातानामसद्वशी समेनम् वर्चसासु च देवेभ्यो भागधा असत् यस्य कुर्मो हविर्गृहेणमग्ने वर्धया त्वम् तस्मै देवाधिब्रह्मण्यम् च ब्रह्मणस्पतिः उदुत्वा विश्वे देवाग्ने भरन्तु चित्तिभिः तनो भव शिवतमः सुप्रतीको विभावसुः पञ्चदिशो दैवीर्यज्ञमवन्तु देवीरपामतिम् दुर्मतिम् बाधमानाः राजस्पोषे यज्ञपतिमा भजन्तीः राजस्पोषे अधियज्ञो अस्तात् समिद्धे अग्नामधिमा महानः उक्थवद्भयेज्ञोगभेदस्तप्तम् घर्मम् परिगृह्यायजन्त ऊर्जायज्ञमशमन्तदेवादेव्याय भद्रेजोष्ट्रे देवश्री श्रीमनाः शतपयाः परिगृह्य देवायज्ञमायन्
सूर्यरश्मिर्हरिकेशः पुरस्तात् सविताज्यो निरुदयागुम् अजस्रम् तस्य भूषाः प्रथमय्यादिदेवः सम्पश्यन् विश्वा भुवनानि गोपाः देवा देवेभ्यो अध्वर्यन्तो अस्तर्वीतकुम् समिते समिता यजध्यैः तुरीयो यज्ञो यत्र हव्यमे निरतः पावका आशिषो नो युषन्ताम् विमान एष दिवो मध्य आस्तावप्रियान् रोदसी अन्तरिक्षम् स विश्वाचेदभिजक्ते घृताचेदन्तरापूर्वमपरम् च केवम् उक्षासमद्वो अरुणः सुपर्णः पूर्वस्य योनिम् विदुराविवेश मध्ये योनिः पृष्ठिरस्मामिचक्रमे रजसः पात्यन्तौ इन्द्रम् विश्वावेमधन् समुद्रव्यच सङ्गिरः रथेतमगुम् रथीनाम् वाजानागुम् सत्पदिम् पदिम् सुम्नहो यज्ञो देवागुम् आजवक्षद्यक्षदग्निर्देवो देवागुम् आजवक्षद वाजस्य माप्रहेणोदग्रहेत् अथा सुभद्रागुम् इन्द्रो मे निग्राभेणाधरागुम् अकः उद्ग्राभम् च निग्राभम् च ब्रह्मदेवावेवृधन् अथा सुभद्रानिन्द्राग्ने मे विशोचेनान्यस्यता आशुष्युषाणामुषभो न युग्नो घनः क्षोभनश्कर्षणीनाम् सङ्क्रन्दनानि विदलेकवीरः शतकम् अजयत्सागमिन्द्रः सङ्क्रन्दनेनानि विजेन जिष्णुना गुप्तारेण दुष्यवनेन जिष्णुना अदिन्द्रेण जेन तत्सहध्वय्यथो न रयिषुहस्तेन कृष्णा सैषुहस्तैश्वरिषङ्गिभिर्वशेषग्रसृष्टादुलिशरीन्द्रो गणेन अगम् दृष्टयत्स्वमपापाहुशभ्योद्बधन् वा प्रतिहिताभिरस्ताः बृहस्पते परिजीयार्थेन रक्षोहामित्रागुम् अपपाथमानः प्रभञ्जन् सेनाः प्रमुनो युधाजयन्नस्माकमेऽध्यवितारथानाम् गोत्रभिदम् गोमिदम् वज्रबाहुञ्जयन्तमध्वप्रमणन्तमोजसा इमगुन्दजातानुवीर्यभ्रमिन्द्रगुम् सखायो नसगुणभद्रम् परविज्ञायस्थविरः प्रवीरः सहस्वानुभागे सहमान उग्रः अभिवीरो अभिसत्त्वादो जालेत्रमिन्द्ररथमानिष्ठ गोवित् अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्यरिन्द्रः दुष्यवनः प्रतनाजालयद्योस्माकपुंसेना अवधुप्रयत्सो इन्द्रादाम् नेता बृहस्पतिर्दक्षिणा यज्ञः पुरगेतु सोमः देवसेनानामभिषञ्जलीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुम् शब्द उग्रम् महामनसाम् भुवनच्यवानाम् घोषो देवानाम् चेतामुदस्थात् अस्माकमिन्द्रस्तमुदेशध्वजेष्वस्माकय्यायुषवस्तादिगन्तो अस्माकम् वीरामुत्तरे भवन्तस्मानुदेवा अवताहवेषो उद्धर्मयुधाम्युक्सत्त्वनाम् मामकामाम् महागुंसे रुद्रग्रहम् वाजिनाम् वाजिनाम्युग्रजानाम् जयदामेतु घोषः उपक्नेतु देतानरस्थितावः सन्तु बाहवः इन्द्रावः शर्म यच्छत्तनाशिष्याय च तथा अपशिष्टा परापदशरव्ये ब्रह्मसगुंसिता रक्षामित्रान् प्रविशमेघान् कञ्चनोच्छिषः धर्माणि ये कर्मभिश्चालयामि सोमस्ताराजामुलेनाभिवस्ताम् पुरोर्वरीयो परिवस्ते अस्तु जयन्तम् त्वामनुमदन्तु देवाः चित्रपानाः सम्पदन्ति कुमाराणि शिखानि वा इन्द्राणस्तत्र वृत्तः विश्वाः धर्म यच्छतु प्रागेमनः प्रतिशम् प्रेहि विद्वानग्नेरग्ने पुरो अग्निर्भवेः विश्वासादीर्द्यानो विभाह्योर्जन्नादेर्दिवदेषु दुष्पदे क्रमभ्रमग्निनानागमुक्षगुम् हस्तेषु बिभ्रतः दिवपृष्ठगुम् सुवर्गत्वा मिश्रा देवेर्भिराध्वम् पृथिव्या अहमुदन्तरिक्षमारुहमन्तरिक्षाद्दिवमारुहम् दिवो नागस्य पृष्ठात् सुवर्जोतिरगामहम्
सुवर्यन्तो नापेक्षन्दाद्यागुम् रोहन्ति रोदधि यज्ञम् ये विश्वतो धारकुम् सुविद्वागुम् सोमिते धिरे अग्ने प्रेहि प्रथमो देवयताम् चक्षुर्देवानामुतमर्त्यानाम् यक्षमाना भृगुभिः सजोषाः सुवर्यम् विविधमाना स्वस्ति न क्रोधासा समनसा विलोके धापयते शिशुमेकगुम् समीची यावाक्षामा ऋक्वो अन्तर्विभाजयवाग्यन्धारियन्त्रविनोदाः अनके सहस्राक्षसमोर्धम् शतम् प्राणाः सहस्रमपानाः सहस्रस्य रायणीषुषे तस्मै ते विधे ममाजाय स्मरः सुवर्णोऽधिकरुत्मान् पृथिव्यागुंसेन पृष्ठे पृथिव्याः शीतभासान्तरिक्षमापुणज्योतिषाय विमुक्तपानतेजसा दिशौद्रगुम्भा आयुक्वानः सुप्रतीकः पुरस्तादर्घ्ये स्वाय्यो निमासीत साध्या अस्मिन् सशस्त्रे अभ्युत्तरस्मिन् विश्वे देवानिजमानश्चसीदता एर्घोरज्ञेदीपुरोमोजस्त्रया सौम्यायविष्ठा वागुंसस्वन्दमुदयन्ति वाजाः विधेम देवरमे जन्मन्नज्ञे विधेमस्त्वमेरवरे सशस्त्रे यस्माद्योने रुदायचारिदेकम् प्रत्ये हवेगुम् जजुहुरे समिद्धे आगुंसवितुर्वरेण्यस्त्रित्रामाहम् वृणे सुमतिम् विश्वजन्याम् यामस्य कण्ठोऽहत्रुवीणागुम् सहस्रधाराम् प्रेसामहीङ्गाम् सप्तदे अग्ने समिधः सप्तजिह्वाः सप्तऋषयः सप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयो नीरावणस्वाभृतेन ईदृञ्चान्यादृञ्चैकादृञ्च प्रतिदृञ्चमितश्च संवितश्च तपराः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्मादिश्च सत्यश्च तपाश्चाप्यरुहाः ऋतटिश्च सत्यजिच्च सेनजिच्च सुषेणश्चान्त्यमित्रश्च दूरेण मित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधर्ता च विधारयः ईदृक्षादये तादृक्षासभूषणः सदृक्षासप्रतिसदृक्षासयेतनः विकासश्च संविकासश्च न भूतये स भरतो मरुतो यज्ञे अस्मिन्निन्द्रन्दैवेर्विशो मरुतोऽनुवर्त्मानो यजेन्द्रैवेर्विशो मरुतोऽनुवर्त्मान एवमिमम् यजमानम् दैवेश्वविशो मानुषेश्चानुवर्त्माना भवन्तु जीमोदस्य भवयुक्तम् यद्गर्मीयादिसमतामुपस्थे अनाविद्धया तनुपादयत्तगुम् दत्त्वा धर्मणो महिमापि भक्तो धर्मनागा धर्मनागिञ्जय धर्मना तीव्राः समदोदयेम धर्मशत्रोरपकामम् कृणोति धर्मना सर्वाः प्रतिशोदयेम पक्ष्यन्ति वेदागमेकम् विकर्णम् प्रियगुम् सहायम् परिषस्वजाना योगे वशिङ्केऽपि तथादिधर्मम् जायगुम् समने कारयन्ति ये आचरन्ति समने वयोषा मादेव पुत्रम् विभृतामुपस्थे अपशत्रूरे विद्यतागुम् संविधाने आर्ते इमे विस्फुरन्ति अमित्राणे भक्तीनाम् पिता बहुरस्य पुत्रश्चिष्टातृणोति समनापजत्या इषुभिस्सङ्गाः पृतनाश्च सर्वाः पृष्ठेणिनध्वजे जग्प्रसूतः तिष्ठन्नयति वाजिनः पुरो यत्र यत्र कामयते सुषारथे अभीषूनाम् महिमानम् पनायतमनः पश्चादनुयच्छन्ति रश्मयः एव्रान् घोषान् कृण्वते वृषभानयोस्मार्थेभिः सह वाजयन्तः अवक्रामन्तः प्रमदैरमित्रान् क्षिणन्ति शत्रुगुम् रणपौजयन्तः रथवाहनगुम् हविरस्य नाम यत्रायुधन्ति हितमस्य वर्म तत्रारचमुपसर्गगुम् सदेम विश्वाहामयगुम् सुमनस्य मानाः साधुषगुम् सदः पितरो वयोधाः कृच्छ्रेक्षुतः शक्तिवन्तो गभीराः यत्तदेनायुधवनावृद्धाः सतो वीरा उरवो भ्रातुसाहाः ब्राह्मणादः पितरः सोम्यादः शिवेमाद्यावापृथिवी अनेहसाः पूरानः पादुलितादुदाबुधो रक्षामा
नमस्ते मृगो अस्यादन्तो गोभिः सन्नद्धावदति प्रसूता यत्रानरस्तम् च विदद्रवम् विदत्रास्मभ्यपिषवः शर्म यगुंसन् यजीरे परिगृन्थिनोऽश्वा भवतु न स्थलोः स्वमामतिप्रवेतुनोऽपि शर्म यक्षतु आजघ्नम् दिशान्वेषाम् जघनागुम् उपलिभ्यते अश्वाय विप्रचेतसोऽस्मान् समत्सु चोदय अहिलभोगे परिजेति बाहुञ्जाया हेतुम् परिपादमानः मस्तघ्नो विश्वामयिनानि विद्वान् पुमान् पुमागुम् सम्परिपाद विश्वतः अनस्तजे वेद्मम् गोरिभूया अस्मत्सखा प्रदरणः सुवीरः गोभिः सन्नद्धो अधिवीडयस्वास्थाते जयतुजेत्वानि इमम् प्रतिज्ञापनियमजबुद्धृतम् वनस्पतिभ्यः पर्यावृतगुंसः अपामोज्वानम् परिगोभिरावृतमिन्द्रस्य भद्रगुम् अभिजातसंयज इन्द्रस्य भद्रो मरुतामनीकम् मित्रस्य गर्भो वरुणस्य नाभिः सेवान्नो हव्यजादिञ्जुषाणो देवरथप्रतिहव्यादिभाय अश्वादयपृथिवीमुद्याम् पुरुत्रादेवनुताम् वृष्टितम् जगत् स्वदन्तुभेदयोरिन्द्रेण देवेर्दूराद्दवीयो अपसेधशत्रून् आक्रन्दयपनमोजो न आधानिष्टनिहितुरिता भाषमानः अपप्रोचदन्तुभेदुच्छुनागुम् इदरिन्द्रस्य मुष्टिरति वीणयस्व आमोदय प्रत्यावत्तयेमाख्यकुमद्दुन्दुभिर्वावदीति समश्वपन्नाश्चरन्ति नो नरोऽस्माकमिन्दरतिनोदयन्तु यदक्रम् प्रथमम् जायमानबुद्ध्याम् समुद्रामुदपापुरीरात् शेनस्य पक्षा हरिणस्य बाहू उपस्तुत्यम् मणिजातन्ते अर्वन् यमेण दत्तम् त्रिदयेन मानिमगिन्द्रयेण प्रथमो अध्यतिष्ठते गन्धर्वो अस्य रचनावगर्भाम् सूरातुष्वम् वसपो निरदष्टा असि यमो अस्यादित्यो अर्वन्नसि कृतो गुह्येन व्रतेन असि सोमेन समया विवृत्त आहुस्तेत्रेण दिविबन्धनानि क्रीडिताहुर्दिविबन्धनानि त्रेण्यप्सुत्रेण्यन्तः समुद्रे उदेव मे वरुणश्चान् सर्वनयत्रादाहुः परमञ्जलितम् इमा देवायन्यवमार्जनानीमा सभानागुम् सरितुर्निधानाः अत्रादे भद्राशनापुष्यमृतस्य नाभिरक्षन्ति गोपाः आत्मानम् देवनसानादिजानामो दिवापदयन्तम् पदङ्गम् शिरो अवश्यम् पतिभिस्तुकेभिरेणुभिर्देहमानम् पदत्रे अत्रादे रूपमुत्तमपश्यन् विजेयमानविवापदेगोः यदा देवर्तो अनुभोगमानकादिकृदुष्ठवोढधीरजीतः अनुप्रासो अमर्यो अर्वन्नगावोऽनुभगत्कणीनः अनुव्रातासस्तव दक्षमे यरुणदेवामुये वीर्यन्ते हिरण्यसिंहोजो अस्य पादामनोजपावनगिन्द्रासीत् देवायुधस्य हरिरद्यमायनयो अर्वन्तम् प्रथमो अध्यतिष्ठत् ईर्वान्दादस्य निजमध्यमादस्य कुंशूरनादो दिव्यासो हत्याः अगुंसायमश्रेणिशोऽनिदन्ते यदाक्षिषद्दिव्यमध्वमश्वाः तव शरीरम् पदयस्मर्वन्तव चित्तम् पातयिमध्यजीवान् तव शङ्गानि विष्ठिता पुरुत्रारण्ये विदर्भुरानाचरन्ति उपप्रागाच्छसनम् राज्यर्वादेवद्रेता मनसा गीत्यागः अजः पुरोनीयतेनाभिरस्यानुपश्चात्कवयो यन्ति रेफाः उपप्रागात्वनय्यत्सशस्तमर्वागुणच्छापितरम् मातरम् च अद्यादेवान्यस्ततमोहिगम्यास्ते नासुषेभार्याणि मानो मित्रो वरुणो अर्यमायुन्दभुक्षामरुतः परीक्षन् यद्वाजिनो देवजातस्य सप्तेऽक्षामो विदथे वीर्याणि गण्यर्निजारे प्रसात्प्रावुजस्य राजिम् गभीताम् मुखतो नयन्ति सुप्रानयोगेऽव्यद्विष्करोपेन्द्रापूष्णो प्रियमप्येतिपाथः एतच्छाकः पुरो अश्वेन भागिना पूष्णो भागो दीयते विश्वदेवेभ्यः
अभिप्रियं यत्तु रोडाचमर्मदात्मष्टेकेन गुंसौ श्रवसाय जिन्वति यद्धविष्टमुदुषो देवयानम् निर्मानुषाः पर्यश्वन्नयन्ति अत्राभूष्टः प्रथमो भागयेत् यज्ञम् देवेभ्यः प्रतिवेदयन् नरः भोताग्निमिन्धोऽग्रावग्राभमुदयज्ञस्तादुविप्रः तेन यज्ञेन स्मरङ्कृतेन स्पृष्टेन भक्षणावृणध्वम् यूपप्रस्था उदययूपवाहाश्वशानय्ये अश्वयूपाय रक्षति एतार्पदेवजनम् सम्भरम् युतो तेषामभिगोत्कन्नयिन्वतो उपप्राकारात् सुमन्मेधायमन्मदेवानामासा उपवीतपृष्ठः अन्वेनम् विप्रार्षयोमगम् देवानाम् पुष्टेति कृमासु बन्धुः यद्वाजिनो नाम सन्दानमर्पतो गाशीर्षण्यार्दनार्जुनस्य निर्वाघास्य प्रभृतमास्येर्नगुम् सर्वादाते अपि देवेष्वस्तु निरश्वस्य क्रविशो भक्षिकाशयद्भास्वरोत्स्फुलितो रिक्तमस्ति यद्धस्तयोश्वमितुर्यम् नखेषु सर्वादाते अपि देवेष्वस्तु यतो मध्यमुदरस्यापपादय आमस्य क्रविशो गन्धो अस्ति सुकृतादच्छमितारः कृण्वन्तूतमेशकंसुतपाकम् पचन्तु यत्ते गात्रादग्निना वक्ष्यमानादभिशो गन्निहतस्यावधावति मातद्भूम्यामाश्रिणन्मागृहेषु देवेभ्यस्तु दिशद्भ्यो रातमस्तु ये वाजिनम् परिपश्यन्ति पक्वञ्जलीमाहुस्वरभर्जलहरेति ये चार्वतो मागुंसभिक्षामुपासतमुतो तेषामभिगोर्जन्मयिन्वतो यन्नेक्षणम् मागस्पजन्यामुखायाया मात्राणि यूष्ण आसेचनानि ऊष्मन्यापिधानाचरोणामङ्गाः सोनाः परिभूषन्त्यश्वम् निक्रमणम् निशलनम् निवर्तनम् यच्छपद्वीशमर्पतः यच्च भवो यच्च घासम् जघातसर्वाताच अपि देवेष्टस्तु मान्वाग्यद्धरयद्धूमगन्धर्मोखाभ्राजन्त्यभियुक्तजग्धिः इष्टम् वेदमभिगोत्तम् महत्कृतम् तम् देवासः प्रतिगर्भन्त्यश्वम् यदश्वायमासौ उपस्कृणन्त्यधीवासय्या हिरण्यान्यस्मै सन्दानमर्वन्तम् पद्वीशम् प्रिया देवेष्वायामयन्ति यत्ते सा देवहसा सोकृतस्य वाक्निया वाकृतया वा तुतोदा सुदेवता हविषाध्वरेण सर्वादा ते ब्रह्मणा सूदयामि चतुर्दिगुंशद्वादिनो देवबन्धोर्वम् क्रीडश्वस्य स्मृतिः समेति अच्छिद्रागात्रा वयुनाग्नोदपरुष्पदरुणघुष्याविशस्ता एकस्त्वष्टरश्वस्याविशस्ताद्वायन्तारा भवदस्तशर्तुः ज्ञाने गात्राणामुदुसाग्नो विधातापिण्डानाम् प्रजुहोम्यग्नौ आत्मादवत्प्रिय आत्मा वियन्तम् मा स्वधिस्तनुभादृष्टिपत्ते माते गृद्धरुसिद्धादिगायसिद्धागात्राण्यसिनामितोकः न वापुपेतन्वियतेनैष्यति देवागुञ्जिकेन मधुभिस्तुकेभिः हरितेयम् चापुषति अभोदामास्थाद्वाजे धुलिराधवस्य सुगव्यन्नो वाजे स्वस्मियम् पुंसः पुत्रागम् उदविश्वापुषगम् रयम् अनागास्पन्नो नविक्रणो क्षत्रम् नो अश्वो भरतागम् हविष्माने ॐ अग्नाविष्णो सजोषसेनावर्धन्तु भाङ्गिरः युग्नेवायभिरागतम् पादस्तमे प्रथमस्तमे प्रयतिस्तमे प्रतिष्ठमे धीतिस्तमे कृतस्तमे स्मरस्तमे श्लोकस्तमे श्रावस्तमे श्रुतिस्तमे ज्योतिस्तमे शुभस्तमे प्राणस्तमे आनस्तमे ज्ञानस्तमे सुस्तमे चित्तञ्च महागीतञ्चमे वाक्यमे मनस्तमे चक्षुस्तमे श्रोत्रञ्चमे चक्षस्तमे मलञ्च मपोजस्तमे सहस्तमायुस्तमे जनाजमात्मानमे तनोस्तमे सम्पदमे कर्मजमे ज्ञानजमे स्थानजमे परोगुषितमे शरीरानिजमे ज्येष्ठञ्च महाधिवक्तञ्च मे मन्यस्तमे भावस्तमे नस्तमे अम्भस्तमे देवाजमे महिमाजमे महिमाजमे प्रतिमाजमे अस्माजमे ग्राह्याजमे वृद्धञ्चमे वृद्धस्तमे सत्यञ्चमे श्रद्धाजमे जगच्चमे धरञ्चमे वसस्तमे क्रीडस्तमे क्रीडाजमे मोहस्तमे
च मे निश्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुखं च मे सुखं च मे दुःखं च मे दुःखश्च मे मुक्तं च मे युक्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे मनसश्च मे धर्तं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे युक्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवित्त मे ज्ञातं च मे सोश्च मे प्रसोश्च मे धीरं च मे वयश्च मृतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादश्च मे दीर्घायुक्तं च मे लमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुजनं च मे ऊर्ध्व मे सोमता च मे पयश्च मे रसश्च मे धृतं च मे मधुश्च मे दग्धिश्च मे सचेतश्च मे धृतिश्च मे दृष्टिश्च मे जयित्रं च मावद्भिद्यं च मे रयश्च मे राजश्च मे पुष्कं च मे पुष्टिश्च मे विभुज मे अभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे कृतिश्च मे पूजमाश्च मे अन्नं च मे क्षुच्च मे प्रीहयश्च मे यवाश्च मे बाधाश्च मे निराश्च मे मुद्गाश्च मे धर्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गमश्च मे नवश्च मे श्यामाकाश्च मे दीवाराश्च मे अश्वाच मे मृत्तिकाच मे दिव्यश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीर्षं च मे प्रवश्च मे श्यामं च मे लोहं च मे अग्निश्च महावश्च मे वेरुधश्च मवोषधयश्च मे कृष्णवक्षं च मे कृष्णवक्षं च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पं तां मित्तं च मे मित्तिश्च मे भूतं च मे भूतिश्च मे वसुज मे वसुश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेवश्च महितिश्च मे गतिश्च मे अभ्यश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूजा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे पुष्टा च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे शिरो च महीन्द्रश्च मे मरुदश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे द्यौश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे मूर्धा च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अपुंसश्च मे हस्यश्च मे राभ्यश्च मे अधिपतिश्च मौकापुंसश्च मे अन्तर्यामश्च महेन्द्रवायुवश्च मे नेत्रावरणश्च महाश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे नन्दी च महाग्रहेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च बहुग्रहाश्च मे दिग्राह्याश्च महेन्द्राज्ञश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे महेन्द्रश्च महादित्यश्च मे रामित्रश्च मे धानस्पदश्च मे औष्णश्च मे धात्रीपदश्च मे आर्योजनश्च मे तीर्थश्च मे वधिश्च मे वेदिश्च मे दृष्टियाश्च मे सुखश्च मे मदाश्च मे ग्रावाणश्च मे सर्वश्च मौसहाश्च मे धिजवनेश मे द्रोणगणश्च मे वायव्याश्च मे भूतभुश्च महाधवनीयश्च महाज्ञेयभ्यं च मे वृद्धानं च मे गृहाश्च मे जलश्च मे पुरोडाधाश्च मे प्रजलाश्च मे प्रभुतश्च मे स्वराधारश्च मे अव्यश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे नदिश्च मे धियश्च मे द्यौश्च मे शक्तये अङ्गुलयोधश्च मे यज्ञेन कल्पं तावश्च मे तावच मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोः दृष्ट्याभिहस्तफलं नये च मे यज्ञेन कल्पेताम् सर्वाश्च मे वत्साश्च मे सत्त्वविश्च मे अत्तवीच मे नित्यवाच्च मे नित्यौहीच मे पञ्जाबिश्च मे पञ्जाबी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहीच मे पष्ठवाच्च मे पष्ठौहीच मौक्षा च मे वशाच मे बृहश्च मे बृहच्च मे रड्वाच्च मे धेनुश्च महायं यज्ञेन कल्पताम् दानो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षु यज्ञेन कल्पताम् विश्वात्मै यज्ञेन कल्पताम् महायज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एतादमे तिस्रश्च मे पञ्चच मे सप्तच मे नवच
अष्टविंशतिष्टमे नवविंशतिष्टमे एकविंशतिष्टमे त्रयस्त्रिंशत्तमे त्रयस्सष्टमे अष्टौतमे द्वादशतमे षोडशतमे एकोनविंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे द्वात्रिंशत्तमे षट्त्रिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे द्वादश्च प्रथमश्च विदश्च कृतश्च सुरश्च भुवनश्च भुवनश्चाधिपतिश्च आजोनः सप्तप्रतिशस्त्रसहस्रोपापरावतः आजोनो विश्वेस्थनधानाभिधावतो विश्वे अद्यमरुतो विश्वभूते विश्वे भवन्तग्नयः समिद्धाः विश्वे नो देवावृतागमन्तु विश्वमस्तुद्रविणन्नाजो अस्मे बालस्य प्रथमम् देवारचैर्यातायन्येः अग्निर्द्वामुरस्पदम् मरुतस्वमवीतये वागे वागे वदवाजिनो नोधरेण विक्रामृतायज्ञाः अस्य मध्वः पिबलमालयध्वम् तृप्तायादवधुषक्तेवयानैः वाजः पुरस्तादुतमध्यतो नो वाजो देवायो ऋतुभिः कल्पयामि वाजस्य हि प्रथमोऽन्नमेति विश्वा आशा वाजपतिर्भवेयम् अयः पृथिव्याम् पयोर्धेनुपयो दिव्यन्तरिक्षे पयोधाम् अयस्कवेः प्रतिशः सन्तु मह्यम् संवासजामिपयसाकृतेन संवासजाम्यनवोटदीभिः सोऽहम् वाजकुंसनेयमग्ने नक्तोषासासमनसा विलोपेधापयेते शिशुमेककुंसमेति यवाक्षावा रुक्मान्तर्विभागदेवाक्यन्धारयन्तविनोदाः समुद्रो विलभस्तानाद्ददामः शम्भोर्पयोभोरभिमानाहि स्वाहा मारुतोऽजिमरुताम् गणः शम्भोर्पयोभोरभिमानाहि स्वाहा वस्यरजुरस्वाम् शम्भोर्पयोभोरभिमानाहि स्वाहा अग्निरग्निजपदाभिजयनुजयम् सुवर्णम् वयसाभिहन्तम् येन वयम् पदेन ग्रन्थस्य विष्टपकम् सुवोरुहानाधिनाक उत्तमे इमोके वक्षावटलोपधृत्तिनो व्याभ्यागुम् रक्षाकस्य भाग्यस्यग्ने आभ्याम् पदेव सुकृताम् लोकय्यप्रथमयाये पुराणाः चिदर्थमत्रयो निरुद्धर्द्रक्षस्येन ऋतावाः हिरण्यवक्षस्य गुणोभरण्यम् महान्तस्तेः ध्रुवाभिदत्तः नमस्ते अस्तु नामाभिगुंसे विश्वस्य मोर्धन्नतिष्ठतः समुद्रेणमन्तरायुध्यावापतये भुवने सर्पिते रुद्रो दत्तो दधिम्भिन्दतिरः पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नाविष्ट्यावदा दिवो मोर्धानपृथिव्यानाभिरोर्गमामोढीनाम् विश्वायुशर्मसप्तथा नमस्पते येन हृदयस्तपदा सप्तमादयन्धानाग्निगुम् सुपराभरन्तः तस्मिन्नहन्यतधेनागे अग्निमेतय्यमाहुर्मनवस्तेऽन्नमलिनम् नम् पत्ने धर्मक्षेम देवाः पुत्रेर्भ्रातृहृदवाहिरण्यैः आनविगृह्णानाः सुकृतस्य लोके दिव्यवृत्तेऽधिरोचने दिवः आह्लादो मध्यमलभक्पुरण्यवयमग्निः सर्पनिष्ठेऽजिनानः कृत्ये पृथिव्यानि हि तोतविद्युतः पृथन्यवः अयमग्निर्वीरतमो वयोधाः सहस्तिजो दीप्यदामप्रयच्छन् विभ्राजमानस्य विलस्य मध्यमोक्तिराजदिव्याधाम संवृच्छवद्धमसंवृषादाज्ञेपसोदेवयानाम् कृध्वन् अस्मिन् सशस्तेनभ्युत्तरस्मिन् विश्वे देवायजमानश्च जीवता येनासहस्रम् महसि येनाग्नेदुपवेदसन् येनैयज्ञन्नो महते मयानामयोक्तमः उद्भव्यस्ताज्ञः प्रतिजायुक्तेन विश्वामोक्ते प्रचोषयथामयञ्च पुनः कण्वर्त्यस्तापितनय्यवानमङ्गादागुंसे त्वयिगन्तुमेतम् अयम् ते योतिर्वृत्तयो यतो जातो अलोकसाः अज्ञानम् न ज्ञानोहासानोरद्धयानियम् अमान्येवतो विहवेष्टस्तु वयम् त्वयम् धानास्मनवम् पुषेम अत्यन्तवन्ताम् प्रतिशस्त्रस्य
क्रमिणमायजन्ताम् मय्याशीरस्तु मयि देवहूतिः ऐर्याहोतारावरणन्तभोर्वेष्टास्यामनुवासुवीराः अज्ञम् यजन्तु मयानि हव्याको यः सत्यामनतो मे अस्तु येनो मालिकान् प्रणमच्छनाहम् विश्वे देवासोऽभिभोजता मे चतुर्मे वरुणक्रमाद विश्वे देवादयभ्रम् आहास्ते प्रजयामानोभिर्मारथामत्यजते सोमगायन् अग्निर्मन्यम् प्रतिकृतम् पुरस्तादलब्ध्वा गोपाः परिपाहिनस्त्वम् प्रत्यञ्चोयन्तु लिखितः पुनस्ते वैधाम् चित्रम् प्रबुधा विनेशते धाताधातुनाम् भुवनस्य यस्पतिर्देवम् सविकारमहिमादिधातुम् इमम् यज्ञमस्य नाभा बृहस्पतिर्देवाः पारहम् वेदवानम् यच्छात् गुरुव्यजानो गृहशर्मयकम् बृहस्पतिनावे कुलभूतः पुरुक्षो यः प्रजाये हरियश्च प्रणयम् प्रमाणो वीर्योमापराधाः यनः सपत्रापतेभवम् चिन्त्राग्यध्यापमाधामहेतान् असमारुद्रादित्या उपरिस्फुटम् मोल्प्रविद्येत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रमहुतो हवामहेयो गोचिद्धनिजस्वलीत्यः इमम् नो यज्ञम् जगमेजुषस्वास्य ब्रह्मो हरितो मेदिनम् त्वा अग्नेर्मन्दे प्रथमस्य प्रचेतसोऽयम् पान्त्रिजन्यम् बहवस्तमिन्धते विश्वस्याम् विषक्कविशिवागुम् समीमहे समामुम् जगुम्भसः यस्येकम् प्राणम् न विषत्यजेत जगस्य जातम् जनमानम् च केवलम् सौम्यज्ञम् नाजुजोजो हरेमि समामुम् जगुम्भसः इन्द्रस्य मन्ये प्रथमस्य प्रचेतसोऽग्रस्तो माहुमानुभागुः योगाजुलस्वकृतोऽहमुपगण्डासमामुम् जगुम्भसः यस्सङ्ग्रामम् नयतितम् वशीयुधेयः पृष्टानिसकम् सजयत्रयाणि स्तौमेन्द्रम् नाजितोजो हवेमि समामुम् जगुम्भसः मन्येवाम् मित्रावरुणातस्य वित्तम् सत्यमुदधातुमुभायम् विजयते या राजानकम् सरसय्यातमुग्जातानामुम् च समागतः यो वाकुमनसजलस्मिः सत्यधर्माभिचश्चरन्तमुपयादिदूषयन् स्तोमित्रावरुणानाजितोजो हवेमि तौनामुम् च समागतः राजवस्य विदुर्विकसायनन्महेयात्मन्वक्तिभृतो यौजरक्षरः अवविष्टस्य प्रतिकोपभूतस्तौनामुम् च समागतः उपसचेष्टानाशिलो भेटयोद्धन्ये सत्यरन् सौमिमुन्दविदारन्नाजुतोजो हवेमि तौनामुम् च समागतः अथैनवतीनामक्तभूतयेषु भर्गमष्टौ दिनमेभिरश्वैः एवो देवेश्वरिषि नमो नस्तौनामुम् च समागतः इदयानम् महतरम् सूर्यायः चर्केण संसरमिच्छमानौ सौमिदेवामुष्मिनो नाधितोजो हवेमि तौनामुम् च समागतः अरुणाम् मन्वेभिनाभवन्तु प्रेमाम् वागुम् विश्वामवन्तु विश्वे आसोर्भवे श्रीमानूतयेतेनामुम् चन्त्रेण सह यज्ञमायुधम् वेदितकम् सहस्रदिव्यकम् सर्धः प्रतनासु जिष्णो सौमिदेवान् भरतो नाधितोजो हवेमि तेनामुम् चन्त्रेण सह देवानाम् मन्वेभिनाभवन्तु प्रेमाम् वागुम् विश्वामवन्तु विश्वे आसोर्भवे श्रीमानूतयेतेनामुम् चन्त्रेण सह यदिदम्नाभिषोदिपौरुषेयेन देव्येन स्तोमि विश्वानाम् देवान्नाधितोजो हवेमि तेनामुम् चन्त्रेण सह अननाज्ञानुपतिरम् विदलपते त्वम् वेश्वानरो नमोक्त्या पृष्ठो गिरि एवप्रभेदानुविजयोजो हरिये प्रतिष्ठेन पुनराम् वसूनाम् सौमिद्यानापृथिवीनाधितोजो हवेमि तेनामुम् च समगुम्भसः पूर्वे रोदसे परिवक्रणोदम् क्षेत्रस्य पत्नीमतिलाभ्रूयातम् सौमिद्यावापृथिवीनाधितोजो हवेमि तेनामुम् च समगुम्भसः यच्च वयम् पुरुषत्राय विष्ठावित्वागुम्भस्य कृमागच्छ नागः हृदयस्वस्तागम् वचितेन नागाव्येनागम् सुजिष्वथो विष्णुयज्ञे यथा हतत्मसवो गौर्यच्चित् प्रविशितामुम् च वागिलत्राः एवात्मत्वक्रमम् जाव्यगम् अप्रादान्यज्ञे प्रकारान्
युद्धकाण्डः समाप्तः।